श्रीहनुमत्पञ्चाशत् श्रीमान् श्री रामे कीर्तिमान् भक्तिमान् श्रीरामे श्रीराम रामेत्यनवरतरतो नाम सङ्कीर्तनेयः सीमातीतो विरामो विलसति महिमा यस्य रोमाञ्चकारी क्षेमस्तोमं सकामं गमयतु नमतः श्रीसमीरात्मजो नः भगवते नमोतस्तदनुभगवतेऽप्याञ्जनेयाय चात शब्दं चान्ते चतुर्यां स महदिति बलं यस्य जातं समस्य इत्तं सृष्टं तमष्टादश परिगणितैर रैरक्ष हन्तुः मन्त्रं सर्वेश्च सिद्ध्यै दैता चूड मामे ड्रयामः वीरो यः केसरीति विदितस्तस्य राजो राज्ञोऽज्जनायां पत्न्यां श्रीरामहेतोः समजनितनयो मारुतस्यौरसो यः स्वदीयः सद्यदीयैः प्रभुचरितमहोभाति कृत्यैर्विचित्रैः सद्योऽनुद्यादवद्यं कलिबलकलितं केसरी क्षेत्रजो नः अत्रस्थो जातमात्रः फलमिति कलयन् मित्रमाहूर्तु कामः पुत्रो वायोः पुरायं कृतरयः पुप्लवेयः प्लवङ्गः सत्रायात् उद्रजेत्रा तदनुकृतहनुर्वज्रपातेन डिम्बः पिस्त्रा संस्तभ्य वरममलगणा लम्बितो जृम्बितेन एक सन्न द्वितीय श्रुतिश्रुतिसृषु यः पण्डितश्चातुरास्य प्रीत्या पवनतनयः षड्गुणसप्तसप्तेः शिष्योष्टाङ्गीनव्याकरणचनमति रामभक्तः परं नः दिश्यादायुसुदिदं दश दशल पणरिपुर्भाग्यमारोग्यभोग्यं भयचकितेनात्मना पञ्चमेन तूणीबाणा सनिधौ विपिनमुपगतौ राम रामानुजौतौ शङ्कातडाङ्कुलेन प्रणिधिरिव तयोरतिङ्कं प्रेषितो यः शङ्कातकङ्कापनोदं कलयतु कुशलो भिक्षुवेशो हनुमान् गत्रा सौमित्रिरामावत विपिनपतं तौ कथं वा किमर्थम् आयाता वित्यनेकरय मम रगिरा मध्यमेन स्वरेण सम्यक् शब्दप्रयोगोच्चरणविधियुतेनादृतं चाविलम्बम् प्रश्नैः पृष्टैः प्रतुष्टं रघुपतिमतनो द्वान्मतां यः स दतां कञ्चाच्छौ रक्षन्तौ वनभुवमभितो मुञ्जतां व्यञ्जयन्तौ सज्जानां देवतुल्यौ रघुकुलतिलको प्राञ्जलिः प्राञ्जलोक्तिः युञ्जानस्तेन मैत्री व्यधितरविसुते नाञ्जया सञ्चनाय युञ्जन् सञ्चायताम् न सुहृदयसुहृदो रञ्जनायाञ्जनेयः बालिकालस्य यातो वशमिति महतो नैव शोकस्य कालः पुत्रो राज्ये विशेत्यस्तव झटिति ततो माचिरं राज्ञिरोदीः ताराम्ये बं बचोर्भिर्मृदुमधुरपदैः सान्त्वयामास कर्तव्यं दुःखमध्ये कपिरः कृपया तारयेत् कारयन्नः वर्षान्ते वानराणां दिशि दिशि पृतनां मैथिलीमार्गनार्थं मर्षि स्याः समयमिमं रामचन्द्रेण कृत्वा हर्षि विसृ विस्मृत्य भोगे लगति रवि रविज इत्यस्य बुद्धिं स्खलन्तीं कर्षन् साचिव्यकारी कलयतु हनुमान् नः स मोहव्यपोहं विश्वेष्वां सेवदिस्सन् दशवदनवदं कर्तुमत्रावतीर्नः विश्वासं वायुपुत्रे नयविनयवती प्राप्य रामोऽगुलीयं विश्वासाय प्रियायाह रविसुतवचसा सोर्पयामास यस्मिन् निःश्वासे निर्गमिष्यत्यपि भवतु स नः कस् कश्च नाश्वासहेतुः सीतान्वेषाय भीष्टान् विलमत तिमिरेणावृतं विन्ध्यशैले भीता निष्क्रान्त्यशक्तान् सदयमनुचरां स्थारयिष्यन् गुहायाः सूनुर्वायोर्वचोभिर्मय सूनृतैर्योन्व नैषीत् जापेभ्य सङ्कटेभ्यो भवतु स भगवान् याचितो मोचनाय सुग्रीवाज्ञाविरोधं कलयति युवराज्यङ्गदे बालिपुत्रे तेनानीके कवीनां सपदि विचलिते यः स्वयं रामानुज साम्नाभेदेन भेदयित्वा धर्मे कर्तव्ये चूचुदत्तन् दिशतु स हनुमान् नैपुणं राजतन्त्रे तुङ्गं माहेन्द्रशृङ्गं गणवनशिशिरं धार्तुभिर्नैकरङ्गं त्वत् पादाभिघातैः श्वसितमिव ददन्निष्पतिर् भुजङ्गैः चरदिर्व चरदिर्वमदिवरुधिरं धातुरागैर्विधाय पिङ्गाक्षो जुम्भमानो जलनिधि तरणे तारणं नस्तनोतु ज्ञात्वा श्रीरामपादौ स्थाय माहेन्द्रमौलो बद्धा रामाङ्गुलीयं दृढमतवसने प्रस्थितो वायुसूनुः पारावारस्य पारं परमुरुतरसा यातु कामस्य कामं पारावारस्य पारं गमयतु नमतो घोरसंसार नाम्नः आद्रेस्तद्रूपधारी गगनमुपगतो ह्याय तीर्त्वा समुद्रं छुद्राकारः प्रविष्टो दशमुखनगरीं रौद्ररक्षप्रतिष्ठं निद्राहीनं निरन्नाम् पतिविरहकृशां रामभद्रस्य पत्रीम् मुद्रादानप्रतीता प्रतीता मतनुत हनुमान् यस्स भद्राणीति गत्योत्पत्त्यादिवर्त्य स्वपितरमपि चरद् व्योम्नि वायोरपत्यं प्रीत्या दृष्टं प्लवङ्गैर्जलनिधितरणे चारणैश्च प्रणत्या भीत्या दैत्यैर्विनीत्या सुरवरनिवहैर्योगिभिश्च प्रसत्या स्तुत्या तन्नः प्रसन्नं कुबिशगविषयं शातये द्वातरोगं तातस्याथा धर्मणं गिरिवरमुरसाह्यत्यमैनाकमद्धौ छायाग्राहेण विघ्नं पति सिंहिकां सूदयित्वा नागानां प्रीणयित्वा स विनति सुरसां मातोन्तरायान् पतिस निपतिताः पुत्रो वायोरमित्रो मम तनयमयं पीडयामास राहुं तत्राकाशे जुगृचुः फलमिति तरणिं जातमात्रः प्लवङ्गः सत्रासो येन पुत्रो मम कृती सिंहिकां स्वं जिघां सुं चित्रेणैव क्रमेणा क्षपयतस तथा स्म द्विपक्षम् क्षिणोतु लङ्का संरक्षणी सा राजदान्येव राजधान्येव मूर्ता मूर्छा कमपि वितरता निर्जिता येन सद्यः लङ्कामासन्ननाशं फलितमभिहितं ब्रह्मणा प्राहयस्मै भञ्जात् प्राभञ्जनिन्नः सकलमविकलं विद्विषां दुर्गवर्गम् रामां रामस्य चिन्मन्निश्चरणनगरे सद्य नः सद्य गत्वा वा मास्ता रावणेन प्रसवमपह्यता स्थापितश्चावरोधे श्यामायामे तृतीये विकलितवसना कामिनिरप्यवेक्ष कामं कामस्य नायाद्वश मणिलसुतो नरस पायादपाया युद्धे क्रुद्धेन जित्वा बलजितमतं तं रावणेनान पहत्य बद्धा नीता वरुद्धा सुर पुरवनिता वीक्ष्य शुद्धान्तरङ्गे अद्वा शुद्धान्तरङ्गः कैहस स भवितान्यत्र गाङ्गेय भीष्मात् वृद्धे श्रेष्ठा जनेयादुत कथित इति त्रायतां वायुपुत्रः हीनारामेण सीतामुपवसनकृशां शिंशप्पावृक्षमूले दीनां वीक्षैकवेणीं मलिनपटतरां तर्जितां राक्षसीभिः लीनः पर्णेषु रामं प्रभुमतमनसा तं प्रशंसञ्जगाम यो नः श्रीतत्त्ववेता प्रदिशतु परमम् तस्य तत्त्वस्य बोधं मासो द्वावेव कृत्वा समयमपगते रावणे तर्जयित्वा त्रासं आसाद्य वेण्युद्गतनकरणतो मैथिलीमर्तुकामा प्राणे प्रत्यायिताभूत् प्रभुचरितमतोद्गीयवायोः सुतेन प्रीतिस्वीतः कपिस्स प्रणिपतनपरात् प्रीणवन्प्राणयेन्नः स्वप्नदृष्टं रघुपतिविजयं वर्णयन्त्या प्रसन्ना ता भिन्नोक्तापि सीता भव शरणमिहेत्यां तता स अव्याजेनानुकम्पाकम्पामपचरणपरेऽप्याददानाममोतों वां व्याजापेक्षं स जानन् प्रभुमतिशयितां पातु नः पावमानि रामसौमित्रिणाये परमतविरहात् क्व क्व यातश्च किं किं चक्रे सुग्रीवसख्यं ब्रूहि सर्वं कपेत्वं त्वम् एवं भूयश्च भूयो

नयत्वाञ्जनेयः स्वयं मत्तुल्या मत्तुल्यामुद्दिशिष्टा अपि बहु कपयः सन्ति सैन्ये कपीनां मत्तो न्यूनो न कश्चित् तव पतिर्हतै रावणं जेष्यतीति प्रोच्यो प्रत्यायिष्यन्निव च रिपुबलं तत्समक्षं हनिष्यन् रक्षो शीतिं तमक्षं सचिवसुतगणं योवधि स्ववतान्नः अक्षं रुक्षं समक्षं क्षतिकरविशिकान् लक्षयित्वा क्षिपन्तं वक्षस्योच्छो न क्षणः य चयमयमनयन् सच्चमरस चमोऽपि रक्षोदं चं विपक्ष चपण इदमुपेक्षं न हीत्याक्षिणोद्यः क्षिप्रं चित्वान्तरीक्षान् चितिमधि हनुमान् विक्षदाद्रक्षदान्तः इच्छन् ब्रह्मा सबन्धं त्रुटयितुमधुना रावणेहि पारयामि गच्छन्ने भागतेऽहं किमपि तव हितं रावणं व्याजिहीर्षुः स्वच्छन्दं स्वच्छमेवं तमयमभि दधत् पृच्छपीठादिरूढः पृच्छे नैच्छा विहारः प्रहरतु हनुमान् क्षात्रवान् क्षात्रवात्रः बाले तैलेन सिक्ते पिचुत पिचुतटवलिते दीपिते यातु दाने ज्वाला मालकुलोऽग्निर्जनकसुतया शापितोऽयं तताप लङ्कायां ग्रहरहितं येन दग्धं समस्तं दिग्धां सिद्धो विदग्धः पवनच इह नो ज्ञानदुग्धेन मुग्धान् लङ्कां लङ्कालु दग्धां निशिचररुदितैराकुलामाकलय्य प्रत्यावृत्याम्बुरा शेषस्त मधि हनुमान् वानराणामनीकं निष्पन्दं जातकौतूहलमवहितदि श्रावयामास स सर्व आमूला स्वां कथां यः प्रदिशतु स कथाकारपारिण पारिणतां नः दृष्टासीतेति सा त्वामिदमवददिति श्रोत्रपीयूष मुक्त्वा रामात् सर्वस्वभूतां रघुकुलतिलकाद्यः परिष्वङ्गमाप विक्रान्तं यं समर्थं कपिमतिमुदिता प्राज्ञमूचे शृण्वन् रामायणं यो विचरति भुवनेऽद्यापि स त्रायतां नः यशत्रोः रावणस्य स्वयमयमनुजो देशकालागतोऽत्र निग्राहो ज्ञाह्यतां न व्रजति पी ीतीतरेशु चिवत्सु धर्मात्मा देश कालागत वचन मियूचे चित्तराम से सह स हनुमा धर्म विकर्मी न कैलासं कम्पयित्वा वरमतपसा शम्भुमाराध्य लब्ध्वा वम्बोलिं जम्बशत्रो शलभमिव नयो लक्षते वचसि स्म मृष्टिं तस्य प्राप्नोरसि दशशिरसस्तेन सद्योपनुद्यात् साधुं त्वं श्लाघनीयो रिपुरिति कथितो मारुतिर्भिरुतां नः सानैकं जानकीशं रनुभुवि पतितं मेघनाद स्रविद्धं ग्लानीं भूयो वचन्तं पतितमवरजं वीच सञ्जीवयिष्यन् यो दिव्यौषधीनां हिमगिरिशिखरं यः स आनीतवान् नो हानिं दात्रीं निहन्यात् भूतो हनुमान् वैकुण्ठे शेषनामा भुजकपरिवृढः श्रीपदे दूर्वहो यो जातो रामावतारे दशरथतनयः प्राप्य रामानुजत्वं धृत्वा शक्त्या हतं तं युधि दशशिरसा दुर्वहं दुर्वहत्वं व्यानज्ञो वायुसूनुर्लघुमिह वहतालीलया स्मधुरं सह जम्बाराते विजेतु विजेतुः बलमतविदलन् रक्षसां दम्भवेता डिम्भो वायोरुधायां निकुम्बस्यहंता यो निकुम्भस्य हन्ता अम्भोदिं लङ्कयितवशदिमुपनमयन् जुम्भ्रयां स्वान् बभूव शम्भो रे निगदितस्ताम्बये निगदितस्ताम्भयेत्सम्भ्रमः मायासीतां समक्षं मघवजिदसिना धारितां मारितां च पुत्रो निद्याय वायोरथरघुपतये दुःखमाख्यातुकामः यो गच्छन् राचसैन्द्रावरजव वरजवचनतो वञ्चितं स्व व्यजानात् माया व्यालिं स दुन्वन् जायमानं भयं नः मैथिल्यां विप्रलम्बे रविसुतवचसा प्रेषयामास रामो दूतं वातस्य जातं स जनकतनयनां ज्ञातुमम्बोधिपारं योधनेतं। दशवदनमत प्रेषयन्नासु वार्ताम् देव्यै दूतं ददेयं वितरतु नमता मातिर्हन्त्री स वार्तां संसेव्या शोकवन्यां रघुपतिदयितां क्रूरवाग्राक्षसीनां संहारं यश्चिकीर्षु सदयमभिहितसेविकास्वाम्यदीनाः संरक्षन्तस्तदाज्ञामदयदि तत्कोपराद्योततासां संहार्या नेति देव्या कलयतु सदयां नन्तुषु क्षान्तमन्तुः आदिष्टो राघवेन प्रभुमपि जटिलं स्तण्डिले संविशन्तं नन्दे ग्रामे निविष्टं भरतमपि भरतमभिगतो ज्येष्ठभक्तौ सुनिष्ठं दृष्टा शत्रुघ्नजुष्टं रघुपतिपदवी दत्तदृष्टिं स भक्त श्रेष्ठं मेने मनीषी जनयतु विनयं मारुतिर्मानसे नः नाथस्याथाभिषेके नयनसरसिजस्यादितानन्दबाष्पाष्पं जानानाजानकीं व्यः पतिमतिमतनोद्वारदानेन धन्यं नित्यं सौमित्रिसीतास्वहितरधुवरं वन्दमानो हनुमान् वश्यो दिश्यादवश्यं दिशमतविदिशं व्याश्रुवाणं यशो नः मोक्षं नाथप्रसादात् करगतमतियो व्याक्षिपंस्तस्य गातां गायन् शृण् तदीयं चरितमयमवन्नापदस्य भक्तान् तत्त्वं सत्ये स्थितेभ्यः परममुपदिशन् सञ्चरन् सम्प्रसद्य सद्यशोकं सनुद्यात् सदयमनिलभूः ఏ స్పర్ధాం దాన స్వయమనిలభువా నారదో భక్తిగే गा गानैर्यस्य स्वकीयां ध्रुवदुपलपटे मञ्जितां वीक्षवीनां गाने नूनं हनुमान् प्रथमेति वदन् लञ्जितस्ताञ्जितोऽभूत् मानानीतं न तेभ्यो नये सतनुतां गानविज्ञानदानं रामं स्कन्धाधिरूढं समरभुवि चचारोद्वयन् वर्ष्मणा यो रामं सङ्कीर्तयन् यो विहरिति सततं नं वहन्नेव वाचा रामं ध्यायन् हनुमान् विचरति परितस्तं वहन्मानसेन यात पायादपायादृतपतिमयतां कायवाङ्का न सैर्नः कृष्णं विष्णुं स जानन्नपि परपुरुषं राघवान्त्यावतारं रामाकारे दुदृक्षुः पुनरपि पुरतो मारुतिस्ते न युद्धवान् विभ्राणे राघवस्याकृतिमतपतितः पादयोस्तस्य दास्यं स्पष्टं याचष्ट यस्मं प्रदिशतु भगवान् भक्तियोगं परं नः पुष्पं सौगन्धिकाक्यं हिमगिरिविपिने कृष्णया प्रार्थितं यत् भ्रात्रे भीमाय तस्मै तदवचय कृते काम्यया भ्राम्यते प्राक् सन्दर्श्यानुग्रहं यो व्यतरदपहरन् रोरस्य गन्धं गन्धं संसारबन्धप्रदमप्रहरतात् गन्धवाहात्मजो नः पार्थान्दन्यत्र दिव्यां दृशमधिगमितान् सञ्जयाद्वा प्रबुद्धात् पार्थस्य स्यन्दनाग्रे मारुतेर्वा ध्वजस्तात् सार्तां श्रोतुं हि गीतां परमपुरुषतो निस् निःसृतां कः समर्थः सोऽर्थं गीतोपदिष्टं कपिरुपदिशता तस्मादुञ्जीवनार्थं मध्ये सिन्धोर्भवद् भवद्देरिव भवद...

द्विपञ्चितेन्द्रिययुतमनसात्मा दशास्येन बन्धम् आचार्या देव नन्दत्यनिलभुव इवाकर्णनाथस्य वार्ताम् इत्यध्यामीय रामायणमधिमहितो मारुतिस्ताद्गुरुर्नः लोकेऽध्यालोकहीने सपति कलियुगे संस्कृते लुप्यमाने लोको रामायणं तत्पटतु कथमिति प्राप्य चिन्तां परां तां हिन्दी रामायणं यः कविवरतुलसीदासतो भक्तिभावैः पूर्णं तूर्णं प्रणाय्य व्यवृणुत सनृणां मारुतिश्चारुशीलः क्रव्यादानां विभाव्यं पुरवरमखिलं हव्यवाहेन दत्वा देव्या संसेव्य नव्याम्बुजसदृशपदं सेव्यमाश्रव्यभूयः अम्बर्णे वर्णयिष्य तदत रघुपतेः तीर्णवर्णर्नवम्भोः तूर्णं कर्णावतीर्न कुरुसुत मरुतस्तोत्रमुद्गीर्णमेतत् उग्रं वा शान्तमूर्तिं दशमुखनगरे विष्टमङ्गुष्टमाद्रम् अग्रे सौमित्रीसीतासहितर रघुपतेः तूर्णकर्णावतीर्णां व्यग्रा निध्याय सद्यो निजहेद्बहुता सिद्धे मास् मास्ये दिवांसः सुग्राह्यां पावमानेरितिः नुतिमिमादरेण दधीरान् एतां पञ्चाशतं यः पठति हनुमतः प्रश्रितो या श्रृणोति भक्त्या तात्पर्यमस्य प्रवचनविधिना श्रावयत्यन्यभक्तान् तद्दृष्ट्या कृष्टयक्ष्मोदरह्यदयशिरः कर्कटादीन् सरोगान् उल्लङ्घोलाघभूतसुखमनुभविता शश्वदुल्लासशीलः पत्रं रत्नाकरस्य प्रतितमपि यशो दुस्त दुस्तरत्वे निरस्य यत्रैर्येन प्रणीतैरभवदविसितो रामसीताभियोगः रत्नं इति कविभिर्मारुतेः कीर्तितस्य यत्र स्थयाचने न क्षणमपि विहितो नित्यकल्याणहेतुः श्रीरामो विश्वसर्गस्थितिविलयकरो यः परब्रह्मभूतः भूलोकेन्नावतीर्णो दशल णिविलोपाय मायामनुष्यः चक्रे सन्दर्शया शुभचरितमिषेणैकमादर्शमार्गं स्तोत्रं दासस्य तस्य तस्योदितमनिलभुवस्तन्मुदे तत्सवेदं सुन्दरराजघृतं सुन्दरकाण्डादिनायकस्तोत्रं सुन्दरमेतत् पठिता नन्दते मुक्तः पुमान् रोगात् इति श्रीसुन्दरराजकृता श्रीहनुमत् पञ्चाशत् समाप्ता